श्रीब्रह्मचारिणी स्तोत्रम् ध्यानम् वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरा ब्रह्मचारिणी शुभाम्। श्रीब्रह्मचारिण्यै नमः। ध्यानं समर्पयामि। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि
भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं
ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी
चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्
शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि
तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी
शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम् तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा
चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्।
तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि
भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मा चारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मा चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं
ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी
चारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहम्।